श्रीमद्भागवतमहापुराणं तृतीयस्कन्धः अथ प्रथमोऽध्यायः। विदुरर् उद्धवरै सन्दितल्। श्रीशुक उवाच एवमेतत् पुरा पृष्टो मैत्रेयो भगवान् किल क्षत्रावनं प्रविष्टेन त्यक्त्वा स्वगृहं वृद्धिमत् यद्वा अयं मन्त्रकृद्वो भगवान् अखिलेश्वरः पौरवेन्द्रगृहं हित्वा प्रविवेश आत्मसात्कृतम्। राजोवाच कुत्र शक्तुर्भगवता मैत्रेयेनास संगमः कदा वा सह संवाद एतद्वर्णयन प्रभो न ह्यल्पार्थोदयस्तस्य विदुरस्य अमलात्मनः तस्मिन् वरीयसी प्रश्नः साधुवादोपबृंहितः। सूत उवाच स एव ऋषिवर्योऽयं पृष्टो राज्ञा परीक्षिता प्रत्याहतं सुबहुवित् प्रीतात्मा श्रूयताम् इति। श्रीशुक उवाच यदा तु राजा स्वसुतान् साधून् पुष्णन्न धर्मेण विनष्टदृष्टिः भ्रातुर्यविष्ठस्य सुतान् विबन्धून् प्रवेश्य लाक्षा भवने ददाह। यदा सभायां कुरुदेवदेव्याः केशाभिमर्शं सुतकर्मगर्ह्यं न वारयामास नृभस्नुषायाः स्वास्रैः हरन्त्याः कुचकुङ्कुमानि द्यूते त्वधर्मेण जितस्य साधोः सत्यावलम्बस्य वनागतस्य न याचतोऽधात् समयेन दायं तमोजुषानो यदजातशत्रोः यदा च पार्थः प्रहितः सभायां जगद्गुरुर्यानि जगाद कृष्णः न तानि पुंसाम् अमृतायनानि राजोरुमेने क्षतपुण्यलेशः यदोपहूतो भवनं प्रविष्टो मन्त्राय पृष्टः किल पूर्वजेन अताह तन्मन्त्रदृशां वरीयान् यन्मन्त्रिणो वैदुरिकं वदन्ति अजातशत्रोः प्रतियच्छ दायं तितिक्षतो दुर्विषहं तवागः सहानुजो यत्र वृकोदराहिः श्वशन्रुषाय त्वमलं बिभेषि पार्थांस्तु देवो भगवान् मुकुन्दो गृहीतवान् सक्षितिदेवदेवः आस्ते स्वपुर्यां यदुदेवदेवो विनिर्जिताशेषनृदेवदेवः स एष दोषः पुरुषद्विडास्ते गृहान् प्रविष्टो यमपद्यमद्या पुष्णाशि कृष्णाद्विमुखो गतश्रीः त्यजाश्वशैवं कुलकौशलाय इत्योचिवांस्तत्र सुयोधनेन प्रवृद्धः कोपस्फुरिताधरेण असत्कृतः सत्स्पृहणीयशीलः क्षत्ता सकर्णानुजसौबलेन कयेन मत्रोपजुहावजिह्मं दास्यासुतं यद्बलिनैव पुष्टः तस्मिन् प्रतीपः परकृत्य आस्ते निर्वास्यतामाशु पुराश्वसानः सहितमत्युल्बणकर्णबाणैः भ्रातुः पुरो मर्मसुताडितोऽपि
स्वयं धनुर्द्वारि निधाय मायां गतव्यथो यादुरुमानयानः स निर्गतः कौरवपुण्यलब्धो गजाह्वयातीर्थपदः पदानि अन्वाक्रमत्पुण्यचिकीर्षयोर्व्यां स्वदिष्टिथो यानि सहस्रमूर्तिः पुरेषु पुण्याभवनात्रिकुञ्जेषु अपङ्गतो येषु सरित्सरस्सु अनन्तलिङ्गैः समलङ्कृतेषु चचारतीर्थान्यतनेषु अनन्यः गाम्पर्यटन्मेद्यविविक्तवृत्तिः सदा प्लुतो दशयनोऽवधूतः अलक्षितस्वैरवधूतवेषो रतानि चेरे हरितोषणानि इत्थं व्रजन् भारतमेव वर्षं कालेन यावद्गतवान् प्रभासं तावच्च क्षितिमेकचक्राम् एकादपत्रामजितेन पार्थः तत्रात शुश्राव सुहृद्विनष्टिं वनं यथा वेणुजवह्निशंश्रयं संस्पर्धया दग्धमतानुशोचन् सरस्वतीं प्रत्यगियाय तूष्णीं तस्यां त्रितस्योशनसो मनोश्च पृथोरथाग्ने सरसितस्य वायोः तीर्थं सुदासस्य गवां गुहस्य यच्छ्राद्धदेवस्य स आशिषेवे अन्यानि चेहद्विजदेवदेवैः कृतानि नानायतनानि विष्णोः प्रत्यङ्गमुख्याङ्कितमन्दिराणि यद्दर्शनात् कृष्णमनुस्मरन्ति ततस्त्वदिव्रज्य सुराष्ट्रवृद्धं सौवीरमत्स्यान् कुरुजाङ्गलांश्च कालेन तावद्यमुनाम् उपेत्य तत्रोद्धवं भागवतं ददर्श स वासुदेवानुचरं प्रशान्तं बृहस्पतेः प्राप्तनयं प्रतीतम् आलिङ्ग्य गाढं प्रणयेन भद्रं स्वानामपृच्छद्भगवत्प्रजानां कच्चित् पुराणौ पुरुषौ स्वनाभ्य पाद्मानुवृत्त्येह किलावतीर्णौ आसात उर्व्याकुशलं विधाय कृतक्षणौ कुशलं सूरगेः कच्चित् कुरूणां परमः सुहृन्नो भामस्स आस्ते सुकमङ्गशौरिः यो वै स्वश्रूणां पितृवत् दधाति वरान् वदान्यो वरतर्पणेन कच्चित् वरुताधिपतिर्यधूनां प्रद्युम्न आस्ते सुकमङ्गवीरः यं रुक्मिणी भगवतोऽभिलेभे आराध्य विप्रान् स्मरमादिसर्गे कच्चित् सुखं सात्वतवृष्णिभोज दाशार्हकानाम् अधिपस्स आस्ते यमभ्यषिञ्चच्छतपत्रनेत्रो नृपासनाशां परिहृत्य दूरात् कच्चिद्धरे सौम्यसूतः सदृक्ष आस्ते गृणीरतीनां साधु साम्बः असूतयं जाम्बवती व्रताढ्या देवं गुहं योऽम्बिकया धृतोऽग्रे क्षेमं स कच्चित् युधान आस्ते यः फाल्गुनालब्धधनुरहस्यः लेभेञ्जसादोक्षज सेवयैव गतिं तदीयां यतिभिर्दुरापाम् कच्चिद्बुधस्वस्त्यनमैव आस्ते स्वफल्कपुत्रो भगवत्प्रपन्नः यकृष्णपादाङ्गितमार्गपां सुष्वचेष्टतः प्रेम
विभिन्नधैर्यः कच्चित् शिवं देवकभोजपुत्र्या विष्णुप्रजाया इव देवमातुः या वै स्वगर्भेण दधार देवं त्रयीयता यज्ञवितानमर्थम् अपि स्विधास्ते भगवान् सुखं वो यः सात्वतां कामदुःखो निरुद्धः यमामनन्ति स्म शब्दयोनिं मनोमयं सत्त्वतुरीयतत्त्वम् अपि स्विधन्ये च निजात्मदैवम् अनन्यवृद्ध्या समनुव्रता ये हृदि कसत्यात्मजचारुतेक्ष्णगतादय स्वस्ति चरन्ति सौम्य अपि स्वतोर्भ्यां विजयाच्युताभ्यां धर्मेण धर्मः परिपाति सेतुं दुर्योधनोऽतप्यतयत्सभायां साम्राज्यलक्ष्म्या विजयानुवृत्त्या किं वा कृतागेष्वगमत्यमर्षि भीमो हि वद्दीर्घतमं व्यमुञ्चत् यस्याङ्घ्रिपादं रणभूर्णसेः मार्गं गतायाश्चरतो विचित्रं कच्चित् यशोधारतयूथपानां गाण्डीवदन्वोपरतारिरास्ते अलक्षितो यच्चरकूडगूढो मायाकिरातो गिरिशस्तुतोष यमावुतस्वित्तनयौ पृथायाः पार्थैर्वृतौ पक्ष्मभिरक्षिणीव रेमातौ उद्धाय मृधे स्वरिक्थं परात् सुपर्णाविव वज्रिवक्त्रात् अहो प्रतापी ध्रियतोर्भकार्थे राजर्षिवर्येण विनापि तेन यस्त्वेकवीरोऽधिरथो विजिज्ञे धनुर्द्वितीयः कगुभश्च तस्रः सौम्यानुशोचे तमदः पतन्तं भ्रात्रे परेताय विदुद्रुहेयः निर्यापितो येन सुहृत्स्वपुर्या अहं स्वपुत्रान् समनुव्रतेन सोऽहं हरेर्मर्त्यविडम्बनेन दृशो नृणां चालयतो विधातुः नान्योपलक्ष्यः पदवीं प्रसादाचरामि पश्यन् गतविस्मयोऽत्र नूनं नृपाणां त्रिमदोत्पथानां महीमुहुश्चालयतां च मूभिः वदात् प्रपन्नातिजिगीर्षयेषोऽप्युपैक्षताघं भगवान् कुरूणामजस्य जन्मोत्पथनाशनाय कर्माण्यकर्दुर्ग्रहणाय पुंसां नन्वन्यथा कोऽर्हति देहयोगं परो गुणानामुत कर्मतन्त्रं तस्य प्रपन्नाखिललोकपानामवस्थितानाम् अनुशासने स्वे अर्थाय जातस्य यदुष्वजस्य वार्तां सखे कीर्तयतीर्थकीर्तेः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे विदुरोद्धवसंवादे प्रथमोऽध्यायः। हरे नमः हरे नमः हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।